इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधिः तिवारी। आदौ प्रमुखाः वार्ताः। प्रशासनेन अद्य वक्फ संशोधन विधेयकं निरीक्षणार्थं संयुक्त संसदीय समितिं प्रति प्रेषितम्। विनियोग विधेयक, जम्मू कश्मीर विनियोग विधेयक, वित्त विधेयकानि राज्यसभायां चर्चारतानि सन्ति। बांग्लादेशे नोबेल पुरस्कार विजेतुः प्रोफेसर मुहम्मद यूनुसस्य नेतृत्वे अल्पावधिकरूपेण नियोजित प्रशासनम् अद्य रात्रौ शपथवचनं स्वीकरिष्यति। अपि च पेरिस ओलम्पिकीति क्रीडाकुम्भे भारतीयः मल्लयोद्धा अमन सेहरावतः 57 किलोग्राम वर्गस्य फ्रीस्टाइल इति उपान्त्यचक्रीय क्रीडायां प्रवेशं कृतवान्। इदानीं वार्ताः विस्तरेण। 24,200 वक्फ संशोधन विधेयकं निरीक्षणार्थं संयुक्त संसदीय समितिं प्रति प्रेषितम्। अद्य लोकसभायाम् अस्य विधेयकस्य प्रस्तुतेः अनन्तरं अल्पसंख्यक कार्यमन्त्री किरेन रिजिजुः उक्तवान् यत् प्रशासनं विधिगत निरीक्षणार्थं तत्परमस्ति। असौ अग्रे उक्तवान् यत् केन्द्रप्रशासनस्य विचारः स्पष्टमस्ति। श्री रिजिजुः 95-तमवर्षीयं वक्फ अधिनियम इत्यस्य संशोधनार्थं निम्नसदनस्य पुरः स्थापितवान्। विधेयकं राज्य वक्फ बोर्ड इत्येतेषाम् अधिकारैः कार्यैः च सह सम्बद्धान् विषयान् अवलम्ब्य अस्ति। मन्त्रिणा स्पष्टीकृतं यत् अस्य विधेयकस्य उद्देश्यं धार्मिकनिकायस्य कार्याचरणे हस्तक्षेपकरणं नास्ति। अपि च इदं विधेयकं मुस्लिम समुदायस्य वञ्चित निर्धनवर्गेभ्यः न्यायप्रदानमस्ति। अयं प्रसङ्गः संविधानस्य समवर्तिसूच्याः अन्तर्गतं निहितं वर्तते। केन्द्रप्रशासनस्य च पार्श्वे एतदर्थं पर्याप्तक्षमतापि विद्यते। केन्द्रीय वित्तमन्त्री निर्मला सीतारामन् इत्येषा राज्यसभायां विनियोग विधेयक, जम्मू कश्मीर विनियोग विधेयक, वित्त विधेयकानि च प्रस्तुतवती। एतानि विधेयकानि ह्यः लोकसभायां पारितानि, सम्प्रति राज्यसभायां चर्चारतानि सन्ति। बांग्लादेशे नोबेल पुरस्कार विजेतुः प्रोफेसर मुहम्मद यूनुसस्य नेतृत्वे अल्पावधिकरूपेण नियोजितं प्रशासनम् अद्य रात्रौ शपथवचनं स्वीकरिष्यति। अनेन सहैव सेनाप्रमुखः जनरल वकार उज जमा इत्येषः सूचितवान् यत् प्रायशः 15 जनाः अपि अस्य अल्पावधिक प्रशासनस्य परामर्शाय शपथवचनं स्वीकर्तुं शक्नुवन्ति। असौ देशे 3-4 दिवसेषु च स्थितिः सामान्या भविष्यति इति सम्भावनाम् अपि प्रकटितवान्। अत्रान्तरे सेनया देशवासिनः निवेदिताः यत् केषाञ्चित् जनानां पार्श्वे यदि हिंसा, वध, पारस्परिक संघर्षाणां सञ्चेतना आगमिष्यति तदा पीडितजनैः निकटस्थे सैन्यशिबिरे सम्पर्कः साधितव्यः इति। प्रधानमन्त्रिणः नरेन्द्रमोदिनः शनिवासरे भूस्खलनेन व्याकुलितं वायनाड नगरं प्रति भ्रमणं निर्धारितमस्ति। प्रधानमन्त्रिणः कन्नूर वायनाड नगरयोः भ्रमणार्थं सर्वाः व्यवस्थाः क्रियन्ते। यात्रायाः पूर्वम् अद्य कन्नूर वायनाड नगरयोः सुरक्षासमितयः अपि आयोजिताः। प्रधानमन्त्री वायनाड नगरस्य भूस्खलनेन प्रभावितस्य क्षेत्रस्य उदग्रविमानेन सर्वेक्षणं करिष्यति इति सम्भावना दरीदृश्यते। अत्रान्तरे केरल कर्नाटकयोः सेनाविभागेभ्यः आहूताः प्रायशः 500 सैनिकाः वायनाड नगरात् प्रत्यागन्तुं निश्चितवन्तः। नवनिर्मितं बैली सेतुं सुदृढीकर्तुं दलमेकम् उदग्रविमानान्वेषण दलं च इतोपि कतिपयानि दिनानि यावत् वायनाड नगरे एव स्थास्यन्ति। अद्य अपराह्णे मण्डलसमहर्ता कार्यालये सशस्त्रसेनाबलं स्नेहपूर्वकं गमनानुमतिं प्राप्तवत्। राज्यमन्त्रिणौ पीए मोहम्मद रियासः एके ससीन्द्रन् च उपस्थितौ आस्ताम्। विगत 9 दिनानि यावत् प्रचलितस्य अन्वेषणस्य उद्धारकार्यस्य च कृते स्थानीयजनैः दत्तसमर्थनाय सेनाकर्मचारिणः कृतज्ञतां प्रकटितवन्तः।
संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज़ ऑन AIR इति चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। राष्ट्रपति पदासीना द्रौपदी मुर्मुः अद्य स्वीय न्यूजीलैण्ड देशस्य यात्रावधौ वेलिंगटन स्थिते प्रशासकीय सदने प्रधानमन्त्रिणा क्रिस्टोर लक्सन इत्यनेन उपप्रधानमन्त्रिणा विदेशमन्त्रिणा च विन्स्टन पीटर्स इत्यनेन साकं द्विपक्षीय वार्तां विहितवती। अत्रावधौ सीमा शुल्क सहयोग परम्परागत चिकित्सा नवीकरणीयोर्जा प्रसंगेषु चर्चा समनुष्ठिता। अस्माकं वार्ताहरेण विज्ञापितं यत् उभौ नेतारौ सकारात्मक स्तरे इमां द्विपक्षीय वार्तां साधितवन्तौ। उभयोः देशयोर्मध्ये व्यापार सहभागित्वमपि सरलं भविष्यति। अपरत्र न्यूजीलैण्ड देशेन एतस्मिन् व्यापार क्षेत्रे संयुक्तानुसन्धान विकासयोः अवसराणां संवर्धनाय मार्गाः अपि प्रशस्तीकृताः अथ च अन्ताराष्ट्रिय सौर संयुतेः अनुमोदनमपि विहितम्। रक्षामन्त्री राजनाथ सिंह अद्य पेरिसोलम्पिक क्रीडायां पदकद्वय विजेत्र्या मनु भाकर इत्यनया साकं मेलनं कृतवान्। सामाजिक सञ्चारपटले श्रीसिंहः अवोचत् यत् मनु भाकरः पेरिसोलम्पिक क्रीडायां राष्ट्राय 2 कांस्यपदके विजित्य ऐतिह्यं विरचितवती। तस्याः अद्वितीयोत्कृष्टप्रदर्शनेन प्रत्येकं भारतीयाः उत्साहिनः सन्ति। विनेश फोगाट इत्येषा पेरिसोलम्पिक क्रीडायाः मल्लयुद्धस्य निर्णायकद्वन्द्वे शरीरस्य अतिभारस्य कारणेन ह्यः अयोग्या घोषिता जाता। तदनु एषा मल्लयुद्धक्रीडिका क्रीडायाः संन्यासस्य घोषणां कृतवती। अनया इमा सूचना X इत्याख्ये अन्तर्जालपटले समुद्घोषिता। 24,200 24,200-25,200 वित्तीयवर्षाय स्वकीयायाः तृतीयायाः द्वैमासिकसमित्याः उपवेशने भारतीय रिजर्व बैंक इत्यनेन प्रवर्तमान वित्तवर्षाय सकलगृह उत्पादस्य वृद्धिमूल्यस्य पूर्वानुमानं 7.2% इति यथावदेव स्थापितम्। भारतीय रिजर्व बैंक इत्येतस्य प्रमुखः शक्तिकान्त दासः सूचितवान् यत् मौद्रिकनीति समितिः 6 सदस्येषु 4 सदस्यानां बहुमतेन निक्षेपमूल्यं 6.5% अपरिवर्त्य निर्णयं निर्णीतवती। भारतीय रिजर्व बैंक इत्याख्येन नैरन्तर्येण नवमवारमपि नीतिगतमूल्यं यथावदेव स्थापनस्य निर्णयः गृहीतः। अद्य श्रावण शुक्ल चतुर्थ्यां संस्कृतभाषायां शपथग्रहणस्वीकर्तॄणां सांसदानां सम्मानसमारोहः मुख्यसमितिकक्षः नवदेहली इत्यत्र संस्कृतभारती पक्षतः संसदीय भवनस्य सौध इत्यत्र आचर्यते। 18 लोकसभायां 22 अथ च वर्तमान राज्यसभायां 3 माननीयाः सांसदाः संस्कृतभाषया शपथं विधाय आत्मनः संस्कृतानुरागं शास्त्रसंरक्षण संकल्पं च प्रकटितवन्तः। तादृशाः आहत्य 25 सदस्याः सन्ति। कार्यक्रमे मुख्यातिथिः केन्द्रीय शिक्षा राज्यमन्त्री भारत सर्वकारः डॉ सुकान्त मजुमदारः, मुख्यवक्ता च अखिल भारतीय संगठन मंत्री संस्कृत भारती दिनेश कामतः आस्ति। पेरिस ओलम्पिक इति क्रीडाकुम्भे भारतीय मल्लयोद्धा अमन सेहरावतः अल्बानिया देशस्य जेलिम खान अबकारोवं पराजित्य 57 किलोग्रामस्य फ्रीस्टाइल इति मल्लयुद्धवर्गस्य उपान्त्यचक्र क्रीडायां प्रवेशं कृतवान्। तस्य विजयेन भारतस्य मल्लयुद्धे पदकस्य आशा पुनः प्रज्वलिता। विशेषतः ह्यस्तनस्य विनेश फोगाटस्य हृदयविदारक प्रकरणानन्तरम्। तदतिरिक्तम् ओलम्पिक विजेता नीरज चोपड़ा कुन्तलक्षेपणस्य अन्तिमचक्रे स्वस्य उपाधिं रक्षितुं लक्ष्यं करिष्यति। भारतीय हॉकी दलं स्पेनदेशं विरुध्य कांस्यपदकाय क्रीडिष्यति। इति वार्ताः।